नमो वः मित्राणि। अहं रामचन्द्रसाहु, राष्ट्रीयसंस्कृतविश्वविद्यालयस्य शिक्षाशास्त्री द्वितीयवर्षीयः छात्रः। अद्य वयं समावेशिशिक्षा अधीनस्थः एकः बिन्दुः अधिगमकठिनतायुक्तबालानाम् आवश्यकतानां समाधानम् इति विषये चर्चां कुर्मः। अस्मिन् विषये पठनात् प्राक् अस्माभिः बिन्दुत्रयं ज्ञातव्यं भवति। आदौ भवति एम्पैर्मेण्ट्। एम्पैर्मेण्ट् नाम अवयवदोषः। अवयव नाम अङ्गः। अस्माकं शरीरे विद्यमाने कस्मिन्नपि अङ्गे यदि असमानता दृश्यते तर्हि अस्माकम् एम्पैर्मेण्ट् अस्ति इति वक्तुं शक्नुमः। उदाहरणं, यदि कस्यचित् बालकस्य कर्णसम्बन्धिसमस्या अस्ति, तस्य कर्णे कापि समस्या अस्ति, तदर्थं सः सम्यक् श्रोतुं न शक्नोति वा किमपि, तर्हि तस्य श्रवणावयवदोषः हियरिङ्ग् एम्पैर्मेण्ट् भवितुं शक्नोति। द्वितीयः बिन्दुः अस्ति अक्षमता, डिसेबिलिटि। डिसेबिलिटि नाम अक्षमता तदा भवति यदा अवयवदोषस्य कारणेन अवयवे या समस्या अस्ति तया कारणेन बालकः सामान्यतया कर्तव्यं दैनन्दिनकार्याणि कर्तुं न शक्नोति, तदा भवति अक्षमता। उदाहरणम्, एकस्य बालकस्य कर्णसमस्या अस्ति, तर्हि सः पर्याप्तं श्रोतुं न शक्नोति, तदा तस्य श्रवण अक्षमता, हियरिङ्ग् डिसेबिलिटि इति वक्तुं शक्नुमः। अनन्तरमस्ति हेण्डिकेप्। हेण्डिकेप् नाम कश्चन व्यक्तिः अवयवदोषस्य अथवा अक्षमतायाः कारणेन तस्य दैनन्दिनजीवने कार्याणि कर्तुं न शक्नोति। सा समस्या तस्य दैनन्दिनकार्यं प्रभावयति चेत् तां स्थितिं वयं सामाजिकप्रतिबन्धः इति वक्तुं शक्नुमः, हेण्डिकेप् आङ्ग्लभाषायाम्। उदाहरणम्, एकः बालकः अस्ति, तस्य श्रवणावयवदोषः जातः, सः सम्यक्तया श्रोतुं न शक्नोति, तर्हि एषा समस्या तस्य कक्षायां प्रभावयति, नाम प्रभावं जनयति। यथा बालकः अध्यापकस्य वचनं सम्यक्तया श्रोतुं न शक्नोति, तर्हि तदा तां स्थितिं वयं सामाजिकप्रतिबन्धः, हेण्डिकेप् इति वक्तुं शक्नुमः। इदानीं वयं जानीमः अवयवदोषः। नाम एतावत् वयं ज्ञातवन्तः अवयवदोषः नाम एम्पैर्मेण्ट् यदा संशोधनं न भवति, नाम हियरिङ्ग् नाम कर्णे समस्या जाता, तत् संशोधनं कर्तुं वयं न शक्नुमः चेत् सा अक्षमता भवति। अक्षमता नाम डिसेबिलिटि भवति। पुनः सा अक्षमता व्यक्तेः दैनन्दिनजीवनं प्रभावयति चेत् सः सामाजिकप्रतिबन्धः इति उच्यते। इदानीं वयं एतावत् वयं किं ज्ञातवन्तः? अवयवदोषः किम्, एम्पैर्मेण्ट् किं, डिसेबिलिटि किं, हेण्डिकेप् किम् इति ज्ञातवन्तः। अनन्तरम् अवयवदोषाणाम् अक्षमतानां च प्रकाराः। अवयवदोषाणां वा अक्षमतानां वा केचन प्रकाराः सन्ति, तेषां विषये ज्ञास्यामः। आदौ भवति दृष्टिदोषः। दृष्टिदोषः नाम विजुवल् एम्पैर्मेण्ट्। दृष्टिदोषः यदा बालकस्य दृष्टिशक्तौ हानिः अथवा असामान्यता भवति, तदा सः सम्यक् द्रष्टुं न शक्नोति, एतद् दृष्टिदोषः इति कथ्यते। द्वितीयः अस्ति श्रवणदोषः। यदा कर्णसम्बन्धिसमस्यया श्रवणशक्तिः न्यूना वा बाधिता भवति, तदा बालकः सम्यक् न शृणोति, एषः श्रवणदोषः इति उच्यते। अनन्तरमस्ति शारीरिकविकलाङ्गता। शारीरिकविकलाङ्गता नाम फिजिकल् डिसेबिलिटि, लोकोमोटर् डिसेबिलिटि इति वक्तुं शक्नुमः। यदा शरीरस्य अङ्गेषु दोषः भवति, विशेषतः गमनागमनप्रक्रियायां बाधा उत्पद्यते, हस्ते वा पादे वा, तदा एषा स्थितिः शारीरिकविकलाङ्गता इति कथ्यते। उदाहरणं पाददोषः, हस्तदोषः इत्यादयः।
अनन्तरमस्ति बौद्धिकसंज्ञानात्मकदोषः, काग्निटिव् एण्ड् इण्टेलेक्चुवल् डिसेबिलिटि। यदा बालकस्य चिन्तनशक्तिः, बौद्धिकविकासः, अधिगमक्षमता वा सामान्यस्तरात् न्यूना भवति तदा एते दोषाः दृश्यन्ते। एते बौद्धिकसंज्ञानात्मकदोषाः इति कथ्यते। वयं दोषानाम्, अवयवदोषानां वा अक्षमतानां प्रकाराणां विषये ज्ञातवन्तः। इदानीं वयं समावेशिशिक्षायाः महत्त्वं किमस्ति तस्मिन् विषये जानीमः। समावेशिशिक्षायाः महत्त्वम् आदौ भवति समान अवसरप्रदानम्। अत्र किं भवति, सर्वेभ्यः बालकेभ्यः दिव्याङ्ग अदिव्याङ्गभेदं विना शिक्षायाः समानः अधिकारः लभ्यते। नाम यस्य शरीरे वैकल्यमस्ति तस्य कृते यथा शिक्षा, या शिक्षा प्रदीयते सा एव शिक्षा यस्य वैकल्यं नास्ति तस्य कृते अपि प्रदीयते। एतद् भवति समानावसरप्रदानं। तदनन्तरं सामाजिकसमावेशः। सामाजिकसमावेशः नाम विविधपृष्ठभूमियुक्ताः छात्राः एकत्र अध्ययनं कुर्वन्ति, येन सामाजिक एकता वर्धते। नाम सर्वस्मात् पृष्ठभूमात्, नाम पृष्ठभूमितः छात्राः आगच्छन्ति, तेषु वैविध्यता कल्पनीया। तदर्थं सामाजिकसमावेशः अपेक्षितः वर्तते। आत्मविश्वासविकासः नाम दिव्याङ्गबालकानाम् आत्मविश्वासस्य स्वाभिमानस्य च वर्धनं, तद्भवति आत्मविश्वासविकासः। अन्यदस्ति सहकार्यभावनाविकासः। सहकार्यभावनाविकासः नाम छात्राणां मध्ये परस्परसहयोगः, सहानुभूतिः च विकसितः भवेत्। अनन्तरं भवति विविधतायाः सम्मानः। विविधतायाः सम्मानः नाम छात्राः भिन्नताः स्वीकुर्वन्ति, तेषां प्रति आदरभावः विकसितः भवति। अर्थात् छात्राः भिन्नतां स्वीकुर्वन्ति चेत्, नाम ये दिव्याङ्गछात्राः भवन्ति ते अदिव्याङ्गछात्रैः सह अध्ययनं कुर्वन्ति चेत् दिव्याङ्गछात्राणां कान्फिडेन्स् वर्धते। पुनः अदिव्याङ्गछात्रः दिव्याङ्गछात्रैः सह कथं व्यवहारं कुर्यात् इति जानीयुः। अनन्तरमस्ति विविधतायाः समानः जातः। अनन्तरमस्ति शिक्षणविधीनां सुधारः। शिक्षणविधीनां सुधारः इत्युक्ते अध्यापकाः विविधपद्धतीनाम् उपयोगं कुर्वन्ति, येन शिक्षणम् अधिकं प्रभावी भवति। सत्यं, शिक्षकः यदि विधिभिः शिक्षादानं करोति चेत् सर्वेषां छात्राणां कृते तत् सहायकं भवति। अनन्तरमस्ति समग्रविकासः। समग्रविकासः नाम सर्वेषां छात्राणां बौद्धिक, सामाजिक, भावनात्मकविकासः सम्यक् भवति इति। अग्रे गच्छामः। समावेशनस्य विशेषताः। समावेशनस्य काः विशेषताः सन्ति इति ज्ञास्यामः। आदौ भवति सर्वे छात्राः एकत्र अधीयन्ते, नाम भेदभावं विना एकस्मिन् कक्षायां छात्राः अध्ययनं कुर्वन्ति, येन दिव्याङ्गछात्राणां कान्फिडेन्स् आगच्छति। ये अदिव्याङ्गछात्राः भवन्ति ते दिव्याङ्गछात्रैः कथं व्यवहारं कुर्यात् इति ज्ञानमपि प्राप्नुवन्ति। अनन्तरमस्ति शिक्षकाणां नियमितशिक्षणम्, अर्थात् समावेशिकक्षायाः कृते आवश्यककौशलविकासार्थं शिक्षकाः निरन्तरं प्रशिक्षणं प्राप्नुवन्ति। अनन्तरमस्ति क्षमतायाः केन्द्रितदृष्टिः। क्षमतायाः केन्द्रितदृष्टिः इत्युक्ते छात्राणां दोषेषु न, अपि तु तेषां क्षमतासु ध्यानं केन्द्रितं भवति। नाम कस्य छात्रस्य कुत्र दोषः अस्ति इति न, छात्रस्य कुत्र क्षमता अस्ति इति द्रष्टव्यं भवति। अनन्तरमस्ति व्यक्तिगत अधिगमशैलीनां परिपालनं। नाम प्रत्येकस्य छात्रस्य अधिगमशैलीं दृष्ट्वा
शिक्षणविधयः अनुकूलिताः भवन्ति। अनन्तरमस्ति सर्वेषाम् आवश्यकतानां समुचितसम्मानः, अर्थात् सर्वेभ्यः छात्रेभ्यः समानतया तेषाम् आवश्यकताः पूर्यन्ते। अर्थात् छात्रस्य आवश्यकता कुत्र अस्ति तस्मिन् नाम तत् आवश्यकता पूरणीयं भवति। नाम इक्वालिटि न अपि तु इक्विटी द्रष्टव्यमत्र। अनन्तरमस्ति विविधतायाः तथा व्यक्तित्वस्य उत्सवः, नाम छात्राणां भिन्नताः व्यक्तित्वं च नाम तेषु सम्मानं दातव्यं भवति, उत्सववत् स्वीकृतं भवति। अनन्तरं भवति दृष्टिदोषयुक्तबालानां कृते कक्षायाः अधिकं समावेशीकरणं। ये दृष्टिदोषयुक्तबालाः सन्ति तेषां कृते कक्षायाः शिक्षकरूपेण वयं कक्षायाः समावेशीकरणं कथं कुर्याम इति। आदौ भवति अग्रपङ्क्तौ आसनव्यवस्था, नाम दृष्टिदोषयुक्तबालानां कृते अग्रभागे आसनं निर्दिश्यन्ते येन ते पाठं स्पष्टतया द्रष्टुं शक्नुवन्ति। द्वितीयं भवति समुचितप्रकाशव्यवस्था, अर्थात् कक्षायां पर्याप्तः प्रकाशः व्यवस्थाप्यते येन लेखनपठनयोः सुविधा भवति। तृतीयं भवति विशालाक्षरयुक्तपाठ्यसामग्री, अर्थात् ये पाठ्यसामग्र्यः भवन्ति ते बृहदक्षरैः तथा स्पष्टवर्णैः निर्मितानि भवन्ति। तदनन्तरं भवति वर्धकदर्शकस्य नाम मैग्निफैङ्ग् ग्लास् अस्ति, मैग्निफैङ्ग् ग्लास् प्रदानम्। आवश्यकता अस्ति सति वर्धकदर्शकाः उपलभ्यते येन सूक्ष्मवस्तूनि अपि स्पष्टतया दृश्यन्ते। ब्रेल् लिप्याधारितपाठसामग्री, नाम ये दृष्टिबाधिताः छात्राः सन्ति तेषाम् आवश्यकतानुसारं ब्रेल् लिप्या लिखितानि पाठ्यपुस्तकानि उपलभ्यन्ते। स्पर्शात्मक श्रव्यसहायकसामग्रीणाम् उपयोगः, अर्थात् शिक्षणप्रक्रियायां स्पर्शात्मकं टैक्टिकल तथा श्रव्य ऑडियो साधनानाम् अधिक उपयोगः क्रियते येन अधिगमः सुलभः भविष्यति। अनन्तरं जानीमः श्रवणदोषयुक्तबालानां कृते श्रवणदोषयुक्तविद्यार्थिनां कृते कक्षायाः समावेशीकरणं कथं करणीयं भवति। आदौ भवति विद्यार्थिनः भाषाधिगमशैलीज्ञानं। वयं ये श्रवणबाधिताः छात्राः सन्ति तान् पाठनसमये आदौ ज्ञातव्यः विषयः भवति यत् छात्रः कां भाषां जानाति, नाम सः कां भाषां कियत् जानाति इति आदौ शिक्षकः जानाति चेत् सः तद् ज्ञानं तस्य पाठनसमये सहायकं भवति। अनन्तरमस्ति अग्रभागे आसनव्यवस्था। ये छात्राः नाम लिप् रीडिङ्ग् कुर्वन्ति ते कक्षायाः अग्रभागे उपविशन्ति चेत् अध्यापकस्य लिप् रीडिङ्ग् सम्यक् भावे द्रष्टुं शक्नुवन्ति। अनन्तरमस्ति स्पष्टभाषणं, नाम शिक्षकः यदा भाषणं करोति तदा ये श्रवणबाधितछात्राः सन्ति तेषां मुखं दृष्ट्वा एव भाषणं करणीयं भवति। अनन्तरं भवति समुचितप्रकाशव्यवस्था। कक्षायां पर्याप्तः प्रकाशः भवेत्, अनेन छात्राः मुखाभिव्यक्तयः हस्तचिह्नानि नाम हस्ते यथा सैन् दर्शयामः तं स्पष्टतया द्रष्टुं शक्नुवन्ति। अनन्तरमस्ति ओष्ठपठनसुलभपर्यावरणम्, अर्थात् कक्षायाः वातावरणं तथा व्यवस्थाः भवतु यत् छात्राः सहजतया ओष्ठपठनं कर्तुं शक्नुवन्ति, नाम तथा पर्यावरणं कल्पनीयं भवति अध्यापकैः। अनन्तरं जानीमः शारीरिकवैकल्ययुक्तानां बालानां कृते कक्षा कथं समावेशीकरणं, नाम कक्षायाः समावेशीकरणं कथं करणीयम् अध्यापकैः। टिप्पणीलेखनस्य वैकल्पिकोपायाः। येषां शारीरिक अक्षमता अस्ति ते तु टिप्पणी आदिकं रचयितुं न शक्नुवन्ति, तदर्थं
तेषां टिप्पणादिकं विकल्परूपेण वैकल्प उपायः कोऽपि भवेत्। अनन्तरमस्ति सङ्गणकस्य उपयोगः उत्तमसंवादाय नाम किं सम्प्रेषणाय तथा कार्यसुगतायै सङ्गणकस्य कम्प्यूटर् इत्यस्य उपयोगः भवेत्। अनन्तरमस्ति सुलभासनतालिकाव्यवस्था कक्षायां सुगमप्रवेशयुक्तं नाम सुगमप्रवेशः नाम आक्सेसिबल् सुगमप्रवेशयुक्तम् आसनं व्यवस्था उपयुक्ताः उत्पीठिकाः च प्रदीयन्ते नाम तेषां चेर् आदिकं यद् भवति तत् मूवेबल् भवेत्। अनन्तरं ते उत्पीठिका या अस्ति न तेषां कृते कम्फर्टेबल् भवेत् इति अर्थः। अनन्तरमस्ति लेखकसहायस्य व्यवस्था लेखकसहायस्य व्यवस्था इत्युक्ते कदाचित् छात्रस्य नाम शारीरिकबाधा भवति चेत् सः परीक्षायां लिखितुं न शक्नुवन्ति तदा अध्यापकः लेखकान् आनीय नाम योजनीयं नाम लिखितकार्येषु परीक्षासु च लेखकसहाय्यं कल्पनीयं भवति अध्यापकैः। अनन्तरमस्ति अधिककालप्रदानं नाम दत्तकार्यं भवति चेत् असैन्मेण्ट् भवति चेत् तथा परीक्षासु च अतिरिक्तः समयः दातव्यं भवति ये शारीरिकवैकल्ययुक्तबालाः सन्ति तेषां कृते। अनन्तरं पठामः बौद्धिकवैकल्ययुक्तबालकानां कृते कक्षायाः अधिकं समावेशीकरणं नाम येषां बौद्धिकवैकल्यमस्ति तेषां कृते कक्षायाः कथं समावेशीकरणं भवति अध्यापकैः। आदौ भवति सरलभाषायाः उपयोगः शिक्षकः शिक्षणसमये सरलां स्पष्टां च भाषां सरलया स्पष्टया च भाषया सम्भाषणं करणीयं भवति येन बालकाः विषयं सहजतया अवगन्तुं शक्नुवन्ति। लघुचरणेषु शिक्षणम् इत्युक्ते पाठ्यवस्तु लघुभागेषु विभज्य क्रमशः शिक्षणं क्रियते चेत् अधिगमः सुलभः भविष्यति। पुनः अस्ति पुनरावृत्तेः व्यवस्था नाम विषयः पुनः अभ्यासः क्रियते चेत् ज्ञानं दृढं भवति। अनन्तरमस्ति दृश्यश्रव्यसामग्रीणाम् उपयोगः दृश्यश्रव्यसामग्रीणाम् उपयोगः इत्युक्ते चित्राणि मण्डलानि चार्ट्स् सन्ति श्रव्यसामग्री भवतु नाम एतेषाम् उपयोगेन अधिगमः रोचकः सुलभः च भविष्यति। व्यक्तिगतमार्गदर्शनं नाम प्रत्येकस्य बालकस्य आवश्यकतानुसारं विशेषमार्गदर्शनं प्रदीयते चेत् ते सम्यक्तया पठितुं नाम तेषां पठने अपि रुचिः भवति तेषां समस्यायाः निवारणम् अपि शिक्षकः कर्तुं शक्नोति। अनन्तरमस्ति प्रोत्साहनस्य प्रदानम् इत्युक्ते छात्राणां प्रोत्साहवर्धनाय प्रशंसा प्रेरणा च प्रदेया। अन्तिममस्ति जीवनोपयोगी कौशलविकासः अर्थात् दैनन्दिनजीवनसम्बन्धकौशलानां नाम लैफ् स्किल्स् सन्ति तेषां विकासः अपि शिक्षणस्य भागः भवति। अनेन छात्रः नाम पठने तस्य रुचिः न भवति चेत् सः अन्यस्मिन् मार्गे गत्वा सः धनमुपार्जयितुं शक्नोति। यथा कस्यचित् छात्रस्य पठने रुचिः न भवति तर्हि तस्य कृते ड्रायिङ्ग् आदिकं नाम ड्रायिङ्ग् मध्ये तस्य रुचिः भवति चेत् सा व्यवस्था कल्पनीया भवति यथा सः चित्राङ्कनं कर्तुं शक्नोति। अनेन तस्य कौशलस्य वृद्धिः अपि भवितुमर्हति इति अस्माकं विषयः आसीत्। धन्यवादः।